वेलकम टू EPG पाठशाला पंचमपत्रस्य चतुर्दश पाठः आरभ्यते। भवद्भ्यः स्वागतम्। अस्मिन् पाठ्यांशे मुख्यांशाः भवन्ति ई चाक्रवर्मणस्य इति सूत्रम्, ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रम्, निपात एका जनाङ् इति सूत्रम्, तथा ओत् इत्येतत्, सम्बुद्धो शाकल्यस्य एतावनार्षे इति सूत्रम्। एतेषां सूत्राणां विचाराः प्रवर्तन्ते। अष्टमाध्याये प्लुतः विधीयते, वाक्यस्य टेः प्लुतः उदात्तः इत्यादिना। षष्ठाध्याये प्लुतप्रगृह्य अचिनित्यम् इत्यादिना प्लुतस्य प्रकृतिभावः विहितः। तत्र अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य इति द्वाभ्यां सूत्राभ्यां प्लुतस्य अप्लुतवद्भावः विहितः। अप्लुतवदुपस्थिते इति सूत्रं पूर्वस्मिन् पाठे विचारितम्। सम्प्रति ई चाक्रवर्मणस्य इति सूत्रं विचार्यते। ई चाक्रवर्मणस्य तत्र कौमुदीग्रन्थः ई प्लुतः अचिपरे अप्लुतवद्वा स्यात्, चिनु ही इति, चिनु हीति, चिनु ही इदं, चिनु हीदम् उभयत्र विभाषेयम् इत्येव। चिनु ही इदम् इत्युदाहरणे प्लुतः केन इति जिज्ञासा। चिनु हीदम् इति एकं वाक्यम्। अनन्त्यस्यापि प्रश्नाख्यानयोः इति सूत्रेण अनन्त्यस्य हि पदस्य प्लुतः इति तत्त्वबोधिन्याम् उक्तम्। चिनु हि इत्येतावदेकं वाक्यम्, इदमिति वाक्यान्तरस्थं, विभाषा पृष्ठप्रतिवचने हेः इति सूत्रेण प्लुतः इति नागेशः। किं मया कर्तव्यम् इति पृष्टः सन् कश्चित् उत्तरयति, चिनु हि इदमहं करिष्ये इत्येव। कौमुद्याम् उभयत्र विभाषेयम् इति यत् कथितं तस्य विवरणं। विभाषा त्रिविधा, प्राप्तविभाषा, अप्राप्तविभाषा, उभयत्र विभाषा इति। वचनान्तरेण प्राप्तस्य पक्षे निषेधश्चेत् प्राप्तविभाषा इत्युच्यते। अप्राप्तस्यैव पक्षे विधिश्चेत् अप्राप्तविभाषा इत्युच्यते। क्वचिल्लक्ष्ये प्राप्तस्य पक्षे निषेधः, क्वचिल्लक्ष्ये अप्राप्तस्य पक्षे विधिश्च यदि एकैनैव वचनेन सम्पाद्यते तर्हि उभयत्र विभाषा इत्युच्यते। प्रकृते प्लुतस्य इवर्णस्य अप्लुतवद्भावः विकल्पेन विधीयते। चिनु हि इत्यादि स्थले विभाषा पृष्ठप्रतिवचने हेः इत्यादिना प्लुते कृते चिनु ही इत्यादि। तस्मात् अचिपरे अप्लुतवद्भावः। स च अच् यत्र उपस्थित अवयवः नाम इति शब्दावयवः तत्र अप्लुतवदुपस्थिते इति पूर्वसूत्रेण नित्यम् अप्लुतवद्भावे प्राप्ते अनेन विभाषा क्रियते। यत्र उपस्थितावयवः न सः अच् तत्र अप्राप्त एव अप्लुतवद्भावः विभाषया अनेन सूत्रेण विधीयते। एवञ्च उपस्थितपरकत्वे सति अप्लुतवद्भावे प्राप्ते विभाषा, तदन्यपरकत्वे सति अप्लुतवद्भावे अप्राप्ते विभाषा इति उभयत्र एकैनैव वचनेन विभाषा क्रियते। चिनु ही इदम् इत्यादि स्थले ई चाक्रवर्मणस्य इति सूत्रं सावकाशम्। सुश्लोका इति इत्यादौ अप्लुतवदुपस्थिते इति सावकाशम्। चिनु ही इति इत्यादौ उभयोः प्राप्तौ विप्रतिषेधे परं कार्यम् इति परत्वात् ई चाक्रवर्मणस्य इत्यनेन विकल्पः। चिनु ही इदम् इत्यादौ अप्राप्तः एव अप्लुतवद्भावः विधीयते। एवं कैयटमतं। तदेव मतं कौमुदीकारोऽपि अङ्गीकृत्य उभयत्र विभाषेयम् इत्याह। शेखरे तु
उभयत्र विभाषा पक्षे भाष्यविरोधम् उद्भाव्य अप्राप्तविभाषेयम् इति प्रतिपादितं। तथा हि पूर्वसूत्रात् उपस्थितपदं नानुवर्तते। तथा च उपस्थितेतरावयवे अचिपरे अप्राप्तः अप्लुतोद्भावः विकल्पेन विधीयते अनेनेति वार्तिककारमतं। तदुक्तम् ई चाक्रवर्मणस्येत्यनुपस्थितार्थम् इति। भाष्यकारश्च वार्तिकानुसारेण चिनुही इदं सुनुही इदम् इत्युदाहृत्य वशा इयं वशेयम् इत्यादिषु सर्वत्र अप्लुतवद्भावसिद्धये चाक्रवर्मणस्य इत्येव सूत्रं कार्यम् इत्युक्त्वा ई ग्रहणं प्रत्याख्यातवान्। प्रत्याख्यानञ्च उपस्थितपद अननुवृत्तावेव सङ्गच्छते। तथा हि ईकारप्रत्याख्याने सति अचिपरे प्लुतस्य अप्लुतवद्भावो वा स्यात् इत्यर्थः। तथा च चिनुही इति इत्यादौ अप्लुतवत्वम् अप्लुतवत्व अभावः इति द्वये प्राप्ते अप्लुतवदुपस्थिते इत्यनेन अप्लुतवत्वं विधीयते। चाक्रवर्मणस्य इति विकल्पस्य यत्र अप्राप्तिः तत्र अप्लुतवदुपस्थिते इत्यस्य चारितार्थ्यं वक्तुं न शक्यते इति कृत्वा येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादो भवति इति न्यायेन अप्लुतवदुपस्थिते इत्येतत् वैकल्पिकं चाक्रवर्मणस्येत्येतद्विहितम् अप्लुतवद्भाव अभावं बाधते। यदि उभयत्र विभाषा तर्हि प्रत्याख्याने नित्यम् अप्लुतवद्भावः तदभावे परत्वात् विकल्पः इति फलभेदात् प्रत्याख्यानम् असङ्गतं स्यात्। तस्मात् प्रत्याख्याने तदभावे च उपस्थितपरकत्वे फलैक्याय ईकारग्रहणे सति पूर्वविप्रतिषेधेन नित्यम् अप्लुतवद्भावः इत्येव स्वीकार्यम् इति नागेशस्य आशयः। अनन्तरं शेखरे विद्यते मूलन्तु इति शब्दभिन्ने वैदिकेति शब्दे च इत्येवं परतया कथञ्चित् व्याख्येयम् इत्यस्ति। तद्विवरणम् उभयत्र विभाषेयम् इति कौमुद्यां यदुक्तं तत् कैयडोक्ताशयपरञ्चेत् भाष्यविरोधादुपेक्ष्यम् अथवा तस्य वाक्यस्य अन्यथा व्याख्या कार्या। तथा हि पूर्वसूत्रेण उपस्थिते परे अप्लुतवद्भावः उक्तः अनेन तु उपस्थितभिन्ने परे अप्लुतवद्भावः विकल्प्यते। उपस्थितभिन्नस्थलञ्च द्विविधं वैदिक इति शब्दपरकत्वम् इति शब्दभिन्नपरकत्वम् इति। तदेतत् द्वैविध्यं मनसि कृत्य दीक्षितैः कथितम् उभयत्र विभाषेयम् इति। कथञ्चित् अन्ये इत्येवं वदता नागेशेन व्याख्यायामस्याम् अरुचिः सूचिता। अनन्तरम् ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं व्याख्यातं शेखरे। प्लुतप्रगृह्य अचिनित्यम् इत्यनेन प्लुतस्य प्रगृह्यस्य च प्रकृतिभावः विधीयते। तत्र प्रगृह्यं नाम किम् इत्याकाङ्क्षा। ईदूदे द्विवचनं प्रगृह्यम् अदसो मात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उञः ऊम् ईदूतौ च सप्तम्यर्थे इति नवभिः सूत्रैः प्रगृह्यसंज्ञा विधीयते। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्थले शेखरे एवमस्ति। ईदूदेदन्तमिति द्विवचनमिति संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिनिषेधात् इति भावः इति। तद्विवरणम् ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र ईत् ऊत् एत् द्विवचनं प्रगृह्यम् इति पञ्चपदानि। ईत् ऊत् एत् इति द्विवचनम् इत्यत्र प्रत्येकं विशेषणतया अन्वेति। ईत् द्विवचनम् ऊत् द्विवचनम् एत् द्विवचनम् इति। येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः। तथा च ईदन्तं द्विवचनम् ऊदन्तं द्विवचनम् एदन्तं द्विवचनम् इत्यर्थः। द्विवचनमिति प्रत्ययग्रहणं। यद्यपि प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषा अनुरोधेन
द्विवचनान्तम् इत्यर्थः स्यात् तथापि संज्ञाविधौ प्रत्ययग्रहणे न तदन्तविधिः इति प्रत्ययग्रहणतदन्तविधेः निषेधात् ईदन्तं द्विवचनं प्रगृह्यम् इत्येवमर्थः। अनन्तरं शेखरे अस्ति एदन्तमिति व्याख्याने फलमाह पचेते इति इत्युक्ते यद्यपि ईत् द्विवचनं प्रगृह्यम् ऊत् द्विवचनं प्रगृह्यम् एत् द्विवचनं प्रगृह्यम् इति तदन्तविधिं विना सूत्रार्थे उच्यमानेपि हरि गुरु सीते इत्यादौ प्रगृह्यसंज्ञा सिद्ध्यति। तथापि पचेते इत्यादौ तदन्तविधिं विना न सिद्ध्येत्। तदन्तविधौ च सति हरि गुरु सीते इत्यादौ व्यपदेशवद्भावेन द्विवचनस्य ईदूदेदन्तत्वं बोध्यम्। अनन्तरं निपात एका जनाङ् इति सूत्रम्। अत्र शेखरे एवमस्ति एकाजिति कर्मधारयः वर्त्यपदार्थप्रधानत्वेन अन्तरङ्गत्वात् व्याहरति मृगः इत्यादि निर्देशाच्च तेन प्रेदम् इत्यादौ न दोषः तदाह एकोच् इति। एकाजित्यत्र एकः अच् यस्मिन् सः इति बहुव्रीहिर्वा एकश्चासावच्च इति कर्मधारयो वा इति प्रश्नः। अन्यपदार्थप्रधान बहुव्रीह्य अपेक्षया वर्त्यपदार्थप्रधानत्वात् अन्तरङ्गस्य कर्मधारयस्य सम्भवे स एव उचितः इति समाधानम्। यदि अन्तरङ्गं कर्मधारयमनादृत्य बहुव्रीहिः स्वीक्रियेत तर्हि व्याहरति मृगः इत्यादि सूत्रकारप्रयोगः न उपपद्येत। तथा हि वि आहरति इत्यत्र वेः एकाच्त्वात् प्रगृह्यत्वे यणादेशो न स्यात्। तस्मात् न्यायप्राप्तात् सूत्रकारप्रयोगात् प्रमाणात् प्रकृते कर्मधारयः एव इति निश्चीयते। तथा च प्र इदम् इत्यादौ प्रेदम् इति गुणः एकादेशसिद्ध्यति। अनन्तरं शेखरे अस्ति निपात इति किं चकार अत्र प्रत्ययस्य शास्त्रकल्पितार्थवत्वात् इति। इत्युक्ते सूत्रे निपातपदं किमर्थम् इति प्रश्नः। निपातपद अभावे एका जनाङ् इति सूत्रम्। तदा आङ् भिन्नः आङ् सदृशः एकाच् प्रगृह्यसंज्ञः इति व्याख्याने सादृश्यं यदि अर्थवत्वेन गृह्येत तर्हि चकार अत्र इत्यादौ नलादेः प्रत्ययस्य शास्त्रकल्पित अर्थवत्वात् प्रगृह्यसंज्ञापत्तौ सवर्णदीर्घः न सिद्ध्येत्। तस्मात् सूत्रे निपातपदं प्रयुक्तम् इति। अनन्तरं शेखरे अस्ति वासुदेववाचकस्य अशब्दस्य आङासः अव्ययीभावे आ आत् अम् इत्यादौ सत्यभिधाने स्वतः आङ्भिन्नत्वेन पूर्वान्तवत्वेन निपातत्वेपि प्रगृह्यत्वं न पूर्वान्तवत्वेन आङ्त्व अतिदेशे अतिदिश्यमानधर्मविरुद्ध स्वाश्रयधर्मप्रयुक्तकार्यनिवृत्तेः अतिदेशस्वभावसिद्धत्वात् इति वर्तते। तदाशयः आ आत् इति विग्रहे आ सु अङसि इति स्थिते आङ् मर्यादा अभिविध्योः इति सूत्रेण अव्ययीभावे सुपोधातु प्रातिपदिकयोः इति सुब्लुकि आ अ इति जायते। सवर्णदीर्घे आ इति भवति। अव्ययीभावश्चेति नपुंसकत्वे ह्रस्वो नपुंसके प्रातिपदिकस्य इति नपुंसकह्रस्वत्वे अ इति भवति। ततः सुपि अव्ययादाप्सुपः इति सुपोलुकि प्राप्ते नाव्ययीभावादतों तपञ्चम्याः इति सुपः अमादेशे अ अम् इति जाते। अमिपूर्वः इति पूर्वरूपैकादेशे अम् इति इष्यते। परन्तु पूर्वरूपैकादेशः न सिद्ध्येत्। निपात एका जनाङ् इत्यनेन प्रगृह्यसंज्ञायां प्रकृतिभावापत्तेः। तथा हि अ इत्यस्य पूर्वान्तवद्भावेन आङ्त्वात् निपातत्वं स्वाश्रयम् आङ् भिन्नत्वञ्च तत्र
സ്വാശ്രയം ആംഭിന്നത്വം പൂർവാന്തവദ്ഭാവലബ്ധ നിപാതത്വം ച ആശ്രിത്യ നിപാത ഏകാജനാങ് ഇത്യനേന പ്രഗൃഹ്യ സംജ്ഞ. അത്ര സമാധാനം അതിദിശ്യമാനോ ധർമ്മഃ തദ്വിരുദ്ധം സ്വാശ്രയധർമ്മം നിവർത്തയതി ഇതി അതിദിശ്യമാനസ്യ ധർമ്മസ്യ സ്വഭാവഃ. പ്രകൃതേ ആങ്ത്വരൂപഃ ധർമ്മഃ അതിദിശ്യമാനഃ തദ്വിരുദ്ധം സ്വാശ്രയം ആങ്ഭിന്നത്വരൂപധർമ്മം നിവർത്തയതി. തഥാ ച അതിദിശ്യമാനം ആങ്ത്വധർമ്മം ആശ്രിത്യ അനാങ് ഇതി പ്രഗൃഹ്യസംജ്ഞാ നിഷേധഃ ഏവ അത്ര പ്രവർത്തിഷ്യത്തെ. തഥാ ച ദോഷോ ന ഭവിഷ്യതി. അനന്തരം ശേഖരെ ഓദിതി സൂത്രേ ആ ഉ ഓ ഇത്യത്ര അനാമിതി പ്രതിഷിദ്ധാർത്ഥോയം ആരംഭഃ ഇതി ഭാഷ്യന്തു പര്യുദാസേപി ഗമ്യസ്യ പ്രതിഷേധസ്യ സത്വാത് നാനുപപന്നം ഇതി. തദ് വിവരണം അനാങ് ഇത്യത്ര പര്യുദാസസ്വീകാരെ ഭാഷ്യവിരോധഃ. തഥാ ഹി ഓദിതി സൂത്രം കിമർത്ഥം ആരബ്ധം ഇതി പ്രശ്നെ ആങ് ഉ ഇത്യനയോः സന്ധൗ ഓ ഇതി ജാതേ തസ്യ പൂർവാന്തവദ്ഭാവേന ആങ്ത്വേ അനാമിതി പ്രഗൃഹ്യസംജ്ഞാ പ്രതിഷേധഃ പ്രാപ്നോതി. തസ്മാത് തദർത്ഥമിദം സൂത്രം ഇതി ഉത്തരമുക്തം. പര്യുദാസേ ആങ്ഭിന്നസ്യ ആങ് സദൃശസ്യ പ്രഗൃഹ്യസംജ്ഞാ വിധീയത്തെ. പ്രസജ്യപ്രതിഷേധേ തു ആങ്ങഃ പ്രഗൃഹ്യസംജ്ഞാ പ്രതിഷിധ്യത്തെ. ഓത്സൂത്രേ ഭാഷ്യകൃത പ്രതിഷിദ്ധാർത്ഥോയമാരംഭഃ ഇത്യുക്തത്വാത് പ്രസജ്യപ്രതിഷേധോത്ര ഇത് സ്പഷ്ടം ഇത് പ്രശ്നാശയഃ. സമാധാനം തു പര്യുദാസേ പ്രതിഷേധസ്യ സാക്ഷാത് പ്രതിപാദ്യത്വ അഭാവേപി സഹ ഗമ്യത ഏവ. പ്രസജ്യപ്രതിഷേധേ തു പ്രതിഷേധഃ പ്രത്യക്ഷസിദ്ധഃ. പര്യുദാസ ഇതി പക്ഷേ ഗമ്യം പ്രതിഷേധമാധായ ഭാഷ്യവാക്യം സമർത്ഥയിതും ശക്യത്തെ. അനന്തരം ശേഖരെ അനാമിതി പര്യുദാസാദേവ നിപാതൈകാജ്യരൂപത്വേ ലബ്ധേ നിപാതൈകാജ്യഗ്രഹണം സ്പഷ്ടാർത്ഥം ഇത്യസ്തി. തദ് വിവരണം അനാമിത്യത്ര പര്യുദാസ ആശ്രയണേനൈവ ആങ്ഭിന്നഃ ആങ് സദൃശഃ പ്രഗൃഹ്യസംജ്ഞഃ സ്യാത് ഇത്യർത്ഥോ ലഭ്യത്തെ. തത്ര വ്യാഖ്യാനാത് നിപാതത്വേന സാദൃശ്യേ ഗൃഹ്യമാണേ നിപാത ഏകാച് ഇതി പദദ്വയം കിമർത്ഥം ഇതി പ്രശ്നഃ. സമാധാനം തു സ്പഷ്ടപ്രതിപത്യർത്ഥം ഇതി. ശേഖരേ വർത്തത്തെ സ്വാംഗസമുദായേ സ്വാംഗത്വാഭാവവത് അച്ചസമുദായേ അച്ചത്വാഭാവാത് അജിത്യേവ അച്ചസമുദായഗ്രഹണാഭാവേ സിദ്ധേ ഏകഗ്രഹണം അന്യത്ര വർണ്ണഗ്രഹണേ ജാതിഗ്രഹണാർത്ഥം തേന ധിപ്സതീത്യാദി സിദ്ധിഃ. ജാതിഗ്രഹണാർത്ഥം ഇത്യസ്യ ഉപാത്തജാത്യാശ്രയ ഏകാനേക വ്യക്തിഗ്രഹണാർത്ഥം ഇത്യർത്ഥഃ ഇതി. ഇത്യുക്തെ അവയവസമുദായേ അവയവഃ ഇതി വ്യവഹാരോ നാസ്തി ലോകേ. തഥാ ച അച്ച് ഇത്യുക്തെ അച്ച് സമുദായഃ ഇത്യർത്ഥാഭാവാത് നിപാതഃ അച്ച് അനാങ് ഇത്യേവ സൂത്രമസ്തു. കിമർത്ഥം ഏകഗ്രഹണം ഇതി പ്രശ്നഃ. സമാധാനം ഏതദേവ ഏകഗ്രഹണം ജ്ഞാപയതി വർണ്ണഗ്രഹണേ ജാത്യാശ്രയ സമുദായോപി ഗൃഹ്യത്തെ ഇതി. തേന ധിപ്സതി ഇത്യാദി സിദ്ധ്യതി. ദംഭ് ധാതോഃ സനി ദംഭ ഇച്ഛ ഇതി സൂത്രേണ ഇത്വേ ദിൻഭ് സൻ ഇതി ജാതേ ഹലന്താച്ച ഇതി സൂത്രേണ സനഃ കിത്വേ അനിദിതാം ഹല ഉപധായാഃ ക്നിതി ഇതി സൂത്രേണ നകാരലോപേ ദിഭ് സ ഇതി. ഹലന്താച്ച ഇതി സൂത്രസ്യ ഇക്സമീപാത് ഹലഃ പരഃ ജലാദിഃ സൻ കിത് സ്യാത് ഇത്യർത്ഥഃ. ഹലന്താച്ച ഇത്യത്ര ഹൽഗ്രഹണേന ഹൽത്വജാത്യാശ്രയസ്യ ദിൻഭ് ഇത്യത്ര നകാരഭകാരാത്മകസ്യ സമുദായസ്യ ഗ്രഹണാഭാവേ സൻ ഇക്സമീപഹലഃ പരോ ന ഭവേത്. തസ്മാത് വർണ്ണഗ്രഹണേ ജാത്യാശ്രയ സമുദായോപി ഗൃഹ്യത്തെ. തഥാ ച പ്രകൃതേ ഏകഗ്രഹണാഭാവേ അ ഇ ഉ ഇത്യേവം നിപാതസമുദായേ പ്രഗൃഹ്യസംജ്ഞ ആപദ്യേത. തദ്വാരണാർത്ഥം ഏകഗ്രഹണം സഫലം. അനന്തരം ശേഖരേസ്തി
तेन तित उ शब्दैकदेशस्य अ उ इत्यस्य अनुकरणे अ उ अकरोत् इत्यत्र अनुकरणञ्च अनितिपरम् इति निपातत्वेऽपि प्रगृह्यत्व अभावः एकग्रहणफलं बोध्यम् इति. इत्युक्ते एकग्रहणस्य वर्णग्रहणे जातिग्रहणम् इति ज्ञापनार्थत्वं प्रतिपादितं. तथा च अच्समुदाये प्रगृह्यसंज्ञापत्तिं प्रति कैयटेन अ इ उ अपेहि इत्युदाहृतम्. निपातसमुदाये निपातत्व अभावात् इदं प्रत्युदाहरणं चिन्त्यम् इति चिन्तयन् नागेशः वर्णग्रहणे जातिग्रहणम् इति ज्ञापितस्य अर्थस्य स्वांशे चारितार्थ्यं प्रदर्शयति तित उ इत्यादिना. अ उ इति समुदायस्य अनुकरणभूते अ उ इत्यत्र अनुकरणञ्च अनितिपरम् इति वचनात् निपातत्वमस्ति. अनन्तरं शेखरे वर्तते ननु ङकारस्य क्वाप्य अश्रवणेन ङित् अङित् विवेकः दुर्ज्ञेयः इत्यत आह वाक्यस्मरणयोरिति. वाक्यशब्देन स्वार्थगतम् अनभिमतत्वं स्मरणं विस्मृतस्य स्मृतिविषयता एवं किल तदिति स्मृतार्थनिर्देशः इति. आकाररूपः निपातः शास्त्रे द्विविध पठ्यते. आ इति आङ् इति. परन्तु प्रयोगे इत्संज्ञकवर्णस्य अभावात् आ इति एकविध एव श्रूयते. तथापि अनाङ् इत्यनेन ङकारानुबन्धविशिष्टस्यैव प्रगृह्यत्वनिषेधः. अन्यस्य तु प्रगृह्यसंज्ञा अस्त्येव. अर्थभेदेन च तयोः विविच्यज्ञानं सम्भवति. तथा हि भाष्ये उक्तम् ईषदर्थे क्रियायोगे मर्यादा अभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोः अङित् इति. तयोः प्रयोगभेदः अपि दर्शितः. वाक्ये स्मरणे च यः आकारः प्रयुज्यते सः अङित् भवति, तस्य प्रगृह्यसंज्ञा. तथा हि वाक्ये अङित् इत्यस्य वाक्यार्थगतस्य अनभिमतत्वस्य द्योतकः आकारः अङित् इत्यर्थः. यथा आ एवं नु मन्यसे इति. अस्य वाक्यस्य तात्पर्यम् एवमिति त्वं मन्यसे, परन्तु तथा न इति तदाशयः. स्मरणे आ एवं किल तत् इत्युदाहरणम्. एतावत् वर्तते. अनन्तरम् ओत् इति सूत्रम्. तत्र शेखरे एवमस्ति निपातसंज्ञा चादिपदोपस्थितचादीनां सति सम्भवे अर्थवतामेवेति सार्थकनिपातानां निपातपदेन तत्तदर्थविशिष्टानामेव उपस्थितिरिति गौणमुख्यन्यायेन प्रकृतसूत्रस्थनिपातपदेन गौणार्थानां न ग्रहणमिति गोभवत् इत्यादौ च्यन्ते नास्य प्रवृत्तिः इति. तद्विवरणं तत्र ओत् इति सूत्रस्य ओदन्तो निपातः प्रगृह्यसंज्ञः स्यात् इति. इदानीम् अगौः गौः समपद्यता इत्यर्थे गोशब्दात् अभूततद्भावे सम्पद्यकर्तरि च्युः इति सूत्रेण च्युप्रत्यये गोभवत् इत्यादि इष्यते. परन्तु तत्र गोशब्दस्य च्व्यन्तत्वात् ऊर्यादिच्युडाचश्च इति सूत्रेण निपातसंज्ञायाम् अनेन सूत्रेण प्रगृह्यसंज्ञापत्तौ प्रकृतिभावः स्यात् इति दोषः. किं समाधानम् इति चेत् चादयोसत्वे इत्यादि सूत्रैः निपातसंज्ञा विधीयते. तत्र चादिपदश्रवणे समानानुपूर्वीकाः अर्थवन्तः अनर्थकाश्च शब्दाः यद्युपतिष्ठेरन् तर्हि अर्थवतामेव ग्रहणम् अर्थवद्ग्रहणेन अनर्थकस्य इति न्यायात्. यदा अर्थवतः असम्भवः तदानीमेव अनर्थकानां ग्रहणम्. तथा च अर्थवन्तः अनर्थकाश्च निपाताः सन्ति. तत्र यदा निपातपदग्रहणेषु अर्थवन्तः निपाताः उपतिष्ठन्ते तदा तेषां न केवला आनुपूर्वी उपतिष्ठते, किन्तु अर्थविशिष्टैव आनुपूर्वी उपतिष्ठते. स च अर्थः मुख्यः एव ग्राह्यः न गौणः. गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति न्यायात्. ओकारान्तो निपातः प्रगृह्यसंज्ञः स्यात् इत्यर्थकस्य प्रकृतसूत्रस्य मुख्यार्थविशिष्टे अहो इत्यादौ चरितार्थत्वात् गोभवत् इत्यादौ गौणार्थविशिष्टे न प्रवृत्तिः इति.
अनन्तरं शेखरे वाक्यम् एवञ्च कार्यकालपक्षेऽपि च्वन्तानिपाताः इत्यस्य अनुपस्थितिः एतत्परिभाषावशात् अव्ययसंज्ञादौ तु नैतत्परिभाषाप्रवृत्तिः अनित्यत्वात् अत एव अनर्थकेऽपि निपाते सा संज्ञा सिद्ध्यति इति। तद्विवरणं कार्यकालं संज्ञापरिभाषम् इति पक्षे ऊर्यादिच्युडाचश्च इति निपातसंज्ञासूत्रस्य प्रगृह्यत्वविधिदेशे उपस्थितिः। तथा च मुख्यार्थविशिष्टस्य च्वन्तनिपातस्य सर्वथा असम्भवे गौणार्थस्यापि यदि गौणमुख्यन्यायेन तिरस्कारः तर्हि उपस्थितेरेव वैयर्थ्यप्रसङ्गः इति उपस्थितिसामर्थ्यात् गौणमुख्यन्यायं बाधित्वा प्रगृह्यसंज्ञा स्यात् इति दोषः। समाधानं तु गौणमुख्यन्याय आश्रयणेन गोभवत् इत्यादौ गौणस्थले प्रगृह्यत्वापत्तिं वारयतः भाष्यकृतः प्रामाण्यात् कार्यकालपक्षेऽपि ऊर्यादिच्युडाचश्च इति सूत्रस्य प्रगृह्यसंज्ञासूत्रे अनुपस्थितिः इति स्वीक्रियते। नन्वेवं स्वरादिनिपातमव्ययम् इत्यत्रापि गौणमुख्यन्याय आश्रयणे अव्ययसंज्ञापि न स्यात् इति चेत् न। अव्ययसंज्ञायां गौणमुख्यन्यायस्य तन्मूलभूतायाः अर्थवद्ग्रहणपरिभाषायाश्च अनित्यत्वेन अप्रवृत्तिः इति स्वीकारात् तथा च अनर्थकनिपातानामपि अव्ययसंज्ञा सिद्ध्यति। इदानीं सम्बुद्धौ शाकल्यस्येतावनार्षे इति सूत्रम्। सम्बुद्धिनिमित्तकः ओकारो वा प्रगृह्यः अवैदिके इति शब्दे परे इति सूत्रार्थः। अत्र शेखरे त्रपो इति इत्यादौ प्रगृह्यत्वाय आह सम्बुद्धिनिमित्तक इति इत्यस्ति। इत्युक्ते ओदिति पदमनुवर्तते। सम्बुद्धौ इति सप्तम्यन्तस्य सम्बुद्धौ परे इति चेदर्थः तर्हि विष्णु सु इति स्थिते ह्रस्वस्य गुणः इति गुणे विष्णो सु इत्येवं भवति। येन ह्रस्वात् सम्बुद्धेः इति सम्बुद्धिलोपे प्रत्ययलक्षणेन सम्बुद्धिपरगत्वात् प्रगृह्यसंज्ञायां प्रकृतिभावे विष्णो इति भवति। परन्तु त्रपो इत्यादौ प्रगृह्यसंज्ञा न सिद्ध्येत्। तथा हि त्रपुशब्दात् सम्बुद्धौ त्रपुसु इति स्थिते स्वमोर्नपुंसकादिति सोः लुकि न लुमताङ्गस्येति प्रत्ययलक्षणनिषेधस्य अनित्यत्वात् प्रत्ययलक्षणेन सम्बुद्धिपरगत्वे ह्रस्वस्य गुणः इति सूत्रेण गुणे त्रपो इति भवति। ततः इति शब्दे परे त्रपो इत्येवम्। अत्र सम्बुद्धिपरगत्व अभावात् प्रगृह्यसंज्ञा न सिद्ध्येत्। तस्मादत्र सम्बुद्धौ इत्यस्य सम्बुद्धौ निमित्ते इत्यर्थः स्वीकार्यः। तथा च त्रपो इत्यादौ ओकारस्य सम्बुद्धिपरगत्व अभावेपि सम्बुद्धिनिमित्तकत्वात् प्रगृह्यसंज्ञा सुलभा। अनन्तरं शेखरे वाक्यमस्ति न लुबतेति निषेधानित्यत्वं तु अगतिकगतिः इति। त्रपुशब्दात् सम्बुद्धौ परे स्वमोर्नपुंसकादिति सूत्रेण सम्बुद्धेः लुकि प्रत्ययलक्षणेन सम्बुद्धिपरगत्वमाश्रित्य गुणः क्रियते। यद्यपि न लुमताङ्गस्य इति सूत्रेण प्रत्ययलक्षणनिषेधोऽत्र वर्तते तथापि प्रत्ययलक्षणनिषेधः अनित्यः इत्याश्रित्य सम्बुद्धौ परतः गुणः निष्पाद्यते। यदि च गुणं प्रति प्रत्ययलक्षणनिषेधस्य अनित्यत्वम् आश्रीयते तर्हि प्रगृह्यसंज्ञां प्रत्यपि तथैव अनित्यत्व आश्रयणेन सम्बुद्धिपरगत्वे सुलभे किमर्थं सम्बुद्धौ निमित्ते इत्यर्थकथनम् इति कश्चन आक्षेपः। तत्र समाधानम् इकोजि विभक्ताविति सूत्रे अजिग्रहणेन हे त्रपो हे त्रपु इत्यादौ प्रत्ययलक्षणनिषेधस्य विकल्पेन प्रवृत्तिः ज्ञापिता। प्रगृह्यसंज्ञायां तु तथा अनित्यत्वाश्रयणे नास्ति प्रमाणं। किञ्च अगतिकगत्या क्वचित् प्रत्ययलक्षणनिषेधस्य अनित्यत्वम् आश्रीयते इति कृत्वा सर्वत्र सा गतिः अगतिकगतिः आश्रयणीया इति नास्ति। इह तु गत्यन्तरसद्भावात् तदाश्रयणम् अयुक्तम् इति।
अनन्तरं शेखरे विद्यते संहितायाः विवक्षायामपि अवादिरहितप्रयोगार्थमिदं तद्विवक्षा च वर्णोच्चारणे नियतेन अर्धमात्राकालव्यवायेन उच्चारणेच्छा तदधिककालव्यवायेन उच्चारणेच्छा च तदविवक्षा इति। विष्णो इति विष्णविति इति रूपद्वयसिद्ध्यर्थं सम्बुद्धो शाकल्यस्य यथावनार्षे इति सूत्रेण प्रगृह्यसंज्ञा विहिता। तथा हि प्रगृह्यसंज्ञायां प्रकृतिभावेन विष्णो इति तदभावे एचोयवायावः इति अवादेशे विष्णविति इति। अत्र प्रश्नः संहितायाम् इत्यधिकारे अवादेशो विधीयते, तथा च संहिता यदा विवक्ष्यते तदा अवादेशः, संहितायाः अविवक्षायां तदभावः इति रूपद्वयं प्रगृह्यसंज्ञां विनापि सिद्ध्यत्येव इति। अत्र समाधानं संहिताविवक्षा नाम एकस्य वर्णस्य उच्चारणानन्तरम् अर्धमात्राकाल अवसितेः प्रागेव वर्णान्तरस्य उच्चारणे इच्छा। अर्धमात्राकाल अवसितेः परं वर्णान्तरस्य उच्चारणे इच्छा तदविवक्षा। प्रकृते संहिता यदा विवक्ष्यते तदानीमपि रूपद्वयम् इष्यते, तदर्थं प्रगृह्यसंज्ञा आवश्यकी इति।